इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्तसेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी पोर्ट श्वः ब्लेयरस्थस्य वीर सावरकर अन्ताराष्ट्रिय विमानस्थानकस्य दृश्य श्रव्य आभासीय माध्यमेन नूतनस्य एकीकृत टर्मिनल भवनस्य उद्घाटनं विधास्यति। भारतस्याध्यक्षतायाः अन्तर्गतं G20 देशानां वित्तमन्त्रिणः समेत्य केन्द्रीय बैंकाध्यक्षानां तृतीयोपवेशनम् अद्य गुजरातस्य गांधीनगरे समारब्धम्। नीत्यायोगः राष्ट्रिय बहुआयामी दरिद्रता सूचकांकं प्रसारितवान्। देशे निर्धनता मितिः अपचित्य 14.96% संजातः। राष्ट्रपतिः द्रौपदी मुर्मू प्रोक्तवती यत् भारतीय परम्परायां परोपकारः सर्वतो महत्वपूर्णः मानवीय मूल्यः कथ्यते। अपि च ऋतुविज्ञान विभागः उत्तराखण्ड हिमाचल प्रदेश मध्यप्रदेश ओडिशा झारखण्ड राज्येषु आगामि 5 दिवसेषु भीषण वृष्टेः आशंकां व्यक्तीकृतवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी पोर्ट श्वः ब्लेयरस्थस्य वीर सावरकर अन्ताराष्ट्रिय विमानस्थानकस्य